ॐ श्रीं ह्रीं क्लीं क्लौं गं गणपतये नमः सर्वजनं वरभरदसर्वजनमेव जमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्ति गुरुपिणे ॐ नमः शिवाय ॐ ॐ भौं भौं हौं श्रीगुरुभ्यो नमगलिजल्लवेणुगोपालदत्तात्रेय स्वामिनी ॐ ब्राह्मं ं ॐ ऐं भूं क्रं गणम् ॐ नमः शिवाय वेणुदत्तात्रेय नमः ॐ ग्रौगुरं श्रीं वेणुदत्तलक्ष्मीदेव्यै नमः ॐ कमलालश्रीमेरुचक्रमा नमः ॐ नमः शिवोय नीलकण्ठस्तवः नमो भूतनाथं नमो देवदेवं नमः कालकालम् नमो दिव्यतेजम् नमो भूतनादं नमो देवदेवं नमः कालकालं नमो दिव्यतेजं नमः कामभस्मं नमः चन्द्रशीलं भजे पार्वतीवल्लभं नीलकण्ठम् सदा सिद्ध सदा सदाश्य सदा सुब्रभस्म सदा ध्यानयुक्त सदा ध्यान, सदा ध्यान भजे पार्वती वल्लभम नीलकंठम न चादेशयानम महास्थानस शरीरों गजना सदा जम चादिनाथं पशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं फणीनागकण्ठे भुजाङ्गद्य भुझांग भुजाङ्गाद्यनेकं गडेरुण्डमालं महावीरसूरं कटिव्याघ्रचर्मलेपं भजे वल्लभं। ुद्धगङ्गा शिवा वामभागं दीर्घकेशं सदा मां त्रिनेत्रम् पणिनागकर्णं सदा पालचन्द्रं भजे पार्वती वल्लभौ नीलकण्ठौ शूलधारम् शूलधाराकनाशम सुरेशं परेशम धनेशम गजेश गिरीशम भजे पार्वती वल्लभ नीलकंठ उदाश सुकैलासवास धरा निर्घरेशंथिदेव अजं हेमकल्पद्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुडं रूपवर्णं द्विजैः सम्पटम्पटं तत् शिवं वेदशास्त्रम् अहो दीनवत्थं कृपालुं शिवं तं भजे पार्वती वल्लभं नीलकण्ठम् सदा भावनादं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं महातीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठम् इति श्रीमच्छङ्करयोगीन्द्रविरचितं हि पार्वतीवल्लभास्तकं नाम नीलकण्ठस्तवः सम्पूर्णम् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय श्रीशिवस्तोत्रा देवावोतुः नमो देवादिदेवाय त्रिनेत्राय महात्मने र रक्तपिङ्गलनेत्राय जटा नमो देवादिदेवाय त्रिनेत्राय महात्मने रक्तपिङ्गलनेत्राय जटा मकुटधारिणे भूतवेतालदुष्टाय महाभोगोपवीतिने भीमाट्टघासवक्त्राय कपद्दिस्तानवे नमः

अग्निज्वाल करालाय शिशिबौलिकृते नमः भविष्यत्कृतकापालव्रताय परवेष्टिने तथा सकारिणे तिग्मशूलिने कृतकङ्कण भोजेन्द्रा नीलकण्ठत्रिशूलिने प्रचण्डदण्डकस्ताय बडवाग्निमुखाय च वेदांत वेद्याया नमो यज्ञ नमो नमः दक्ष यज्ञ विनाजाया जगद्भयकराय च विश्वेश्वराय देवाय शिव शंभो भवाय च कपर्दिनेकरालाया महादेवाय ते नमः एवम देवैस्तुत शंभो रुद्र उवाच वाचदेवदेवोऽयं यत्करोमि तदुच्यते इति श्रीवराहपुराणे देवकृतशिवस्तोत्रं सम्पूर्णम् शिवाय नमः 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 शिवाय श्रीशिवस्तुतिः भुद्वा प्रभा वयं देवा ऊतुह नमः सहस्रनीत्राय नमस्ते शूलपाणिने नमः कट्वांगहस्ताय नमस्ते दण्डधारिणे त्वं देह भूतबुद््वाल कोटि भानु सवप्रभ अदर्शनेव यम देवा मूढविज्ञानतोऽधुना नमस्त्रिनेत्रातिहराया शम्भो त्रिशूलपाणि विकृतास्वरूप समस्तदेवेश्वर बुद्ध भाव प्रसीद रुद्राच्युत सर्वभावा भदास्य दन्तान्तकभीमरूप प्रलम्ब विशालदेहाच्युतनीलकण्ठ प्रसीद विश्वेश्वर विश्वमूर्ते भगवत् संस्फोटनदक्षकर्मा गृहाण भागं मकतः प्रधानप्रधानं प्रसीदेवेश्वर नीलकण्ठ प्रपाहिनः सर्वगुणोपपन्ना सीताङ्गरागाप्रतिपन्नमूर्ते कपालधारीं त्रिपुरग्नदेवा प्रपाहिनः सर्वभयेषु चैकम् उमापते पुष्करनाळजन्मा पश्यामि ते सुरेश सर्गारयो वेदवरानन्त साङ्गं सवेद्यां सपदक्रमांश्च सर्वान्निलीनां स्वयि देवदेव

लोका समस्ताः सुखिनो भवन्तु ॐ शान्ते शान्ते शान्तिः स्वस्ति